शाश्वतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। भगवते श्री गणेशाम्बिकाभ्यां नमः। ध्याये ध्यानार्थे पुष्पाणिं समर्पयामि। हस्ते पुष्पाणि गृहीत्वा पूर्णपात्रध्यानं ब्रह्मज्ञानं प्रथमं पुरस्तादुषेमतः सुरचोगेणावः शकुन्या उपमास्य सतस्य विवाह। ब्रह्मणे नमः। आवाहयामि स्थापयामि पूजयामि। हस्ते अक्षतानि गृहीत्वा ॐ अस्यै प्राणा प्रतिष्ठन्तु अस्यै प्राणा चरन्तु च अस्यै दिवर्तमर्चायै मामहेति जगश्चन। ब्रह्मणे नमः। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। स्नानं देवसर्वाशवितुः ब्रह्मणे नमः। स्नानीयं जलं समर्पयामि। सर्वोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि। नैवेद्यं निवेदयामि। ॐ माल्यादीन् सुगन्धेने माल्यादीनि वै प्रभो मया एतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ब्रह्मणे नमः। शर्कराखण्डखाद्यानि दधिक्षीरघृतानि च आहारं भक्ष्यभोज्यं च नैवेद्यं प्रतिगृह्यताम्। ब्रह्मणे नमः। नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। ॐ प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। हस्ते पुष्पाणि गृहीत्वा प्रार्थयेत। आवाहनं न जानामि न जानामि तवार्चनां पूजां चैव न जानामि क्षम्यतां परमेश्वर। ब्रह्मणे नमः। प्रार्थनापूर्वकमनन्तकोटि नमस्कारान् समर्पयामि। हस्ते पुष्पाणि गृहीत्वा प्रथम मेखलायां ब्रह्मध्यानां ब्रह्माज्यानां प्रथमं पुरस्तादुषे मतः गुरुचोगेणावः सगुणा उपमा सविताः सतसजोनिमसतस विवाह। मेखलायां ब्रह्मणे नमः। ध्यायि ध्यानार्थे पुष्पाणि समर्पयामि। द्वितीय मेखलायां विष्णुध्यानं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्री विष्णवे नमः। प्रार्थनापूर्वकमनन्तकोटि नमस्कारान् समर्पयामि। हस्ते पुष्पाणि गृहीत्वा श्रीकरौले शङ्करध्यानं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। श्रीकरौले शङ्कर महादेवाय नमः। प्रार्थनापूर्वकमनन्तकोटि नमस्कारान् समर्पयामि। हस्ते पुष्पाणि गृहीत्वा गुरुमातु ध्यानं बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशराभिः धारयन्ते शिवां भजे। भगवती राजराजेश्वर्यै नमः। प्रार्थनापूर्वकमनन्तकोटि नमस्कारान् समर्पयामि। हस्ते पुष्पाणि गृहीत्वा अग्निदेवता ध्यानं ॐ अग्निदेवं आसादयादिह। अग्नये नमः। ध्याये ध्यानार्थे पुष्पाणिं समर्पयामि। नमस्करोमि। त्रिकुण्डस्थिदेवता पूजनं देवशतवाशवितोः पादयोपाद्यं समर्पयामि। हस्तनुखे मुखे आचमनीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि। चन्दनां लेपनं गन्धद्वारां दुराधरदां सर्वभूतानां तामिहोपवै श्रियां। चन्दनां लेपनं समर्पयामि। अक्षतान् समर्पयामि। पुष्पमालां च माल्यादीन् सुगन्धेन माल्यादीन् वै प्रभो माल्यादीनि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। श्रीयज्ञनारायणाय नमः। पुष्पमालां च समर्पयामि। धूपम् आग्रापयामि। दूरश दूर्वधूर्वन्तं दूर्वतं जोष्मा दूर्वदितं दूर्वयं वयं दूर्वा महादेवानां वसवन्यतमगुं सदृतमं पवितमं जुष्टतमं देवभूतमं। श्रीयज्ञनारायणाय नमः। धूपम् आग्रापयामि। प्रत्यक्षदीपम् ॐ चन्द्रमा मनसो जातशो सूर्यो अजायत सोत्राद्वायुश्च प्राणिश्च मुखादग्निरजायत। दीपनारायणाय नमः। दीपं दर्शयामि। हस्तो प्रक्षाल्य नैवेद्यम्। शर्कराखण्डखाद्यानि दधिक्षीरकृतानि च आहारं भक्ष्यभोज्यं च नैवेद्यं प्रतिगृह्यताम्। अग्नये नमः। नैवेद्यं निवेदयामि। नैवेद्यान्ते ऋतुफलम् इदं फलं मया देवा स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। अग्नये नमः। ऋतुफलं समर्पयामि। आचमनीयं जलं समर्पयामि। प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये पानीयं जलं समर्पयामि। उत्तरापोषणं जलं समर्पयामि। हस्तप्रक्षालनं जलं समर्पयामि। मुखप्रक्षालनं जलं समर्पयामि। मुखशुद्ध्यर्थे ताम्बूलं पुङ्गीफलं महादिव्यं नागवल्लिर्जलयुतम् एलादचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। प्रीतायाः पूजायाः साद्गुण्यार्थे द्रव्यदक्षिणां समर्पयामि। प्रार्थयेत। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराजं विहितं विहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। प्रार्थना पूर्वक अनंत कोटि नमस्कारान् समर्पयामि। पंचाहुतिः। ॐ भूः स्वाहा। इदमग्नये नमः। ॐ भुवः स्वाहा। इदं वायवे नमः। ॐ स्वः स्वाहा। इदं सूर्याय नमः। ॐ धन्वन्तरे स्वाहा। इदं धन्वन्तरे नमः। ॐ प्रजापतये स्वाहा। इदं प्रजापतये नमः। यथावाणप्रहाराणां कब्जं वारिभवेत् तत्रैव गातानां शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु कल्याणमस्तु। अथ सा कल्याहुतिः। सभी लोग बाबा माँ का ध्यान करते हुए प्रार्थना करते हुए स्वाहाकार का उच्चारण करेंगे। हरिः ओम मा गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे पशो मम गणपतये स्वाहा। स्वाहा। ॐ अम्बे अम्बिके अम्बालिके नमानि तद्गः स्वदृगां काम्बिलवासनिं मायै स्वाहा। स्वाहा। प्रभज्यानां प्रथमं पुरस्ताद्विषेमतः सुरजोपेन आवह सवन्या उपमा अजविष्ठाः शतस्य जोनिः शतस्य विवाह। ब्रह्मणे स्वाहा। स्वाहा। त्रीणि विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन्ना विष्णवे स्वाहा। स्वाहा। नमः धम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च रुद्राय स्वाहा। स्वाहा। दृश्यते लक्ष्मीश्च प्रियां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्याप्तं मा निखाणमुम्मयिखाण सर्वलोकं मयिखाण। श्रियै स्वाहा। स्वाहा। रुद्राहुतिः उदितं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मा। सूर्यादि नवग्रहमण्डल देवताभ्यो स्वाहा। स्वाहा। प्रहरणं